श्रीमद्रामायणे वाल्मीकीये आदिकाव्ये उत्तरकाण्डे षड्विंशः सर्गः। रावणाय नलकूबरस्य शापः। स तु तत्र दशग्रीवः सह सैन्येन वीर्यवान् अस्तं प्राप्ते दिनकरे निवासं समरोचयत्। उदिते विमले चन्द्रे तुल्यपर्वतवर्चसि प्रसुप्तं सुमहत् सैन्यं नानाप्रहरणायुधम्। रावणस्तु महावीर्यः निषण्णः शैलमूर्धनि स ददर्श गुणांस्तत्र चन्द्रपादसुशोभितान्। कर्णिकारवनैर्दीप्तैः कदम्बगहनैस्तथा पद्मिनीभिश्च फुल्लाभिः मन्दाकिन्याजलैरपि। चम्पकाशोकपुन्नागमन्दारतरुभिस्तथा चूतपाटललोध्रैश्च प्रियङ्वर्जुनकेतकैः। तगरैर्नारिकेळैश्च प्रियाळपनसैस्तथा आरग्वथैस्तमालैश्च प्रियाळवकुलैरपि। एतैरन्यैश्च तरुभिः उद्भासितवनान्तरे किन्नरा मदनेनार्ताः रक्ता मधुरकण्ठिनः। समं सम्प्रजगुर्यत्र मनस्तुष्टिविवर्धनम्। विद्याधरा मदक्षीबाः मदरक्तान्तलोचनाः योषिद्भिः समसङ्क्रान्ताः चिक्रीडुर्जहृषुश्च वै। घण्टानामिव सन्नादः शुश्रुवे मधुरस्वरः अप्सरोगणसङ्घानां गायतां धनदालये। पुष्पवर्षाणि मुञ्चन्तः नगाः पवनताडिताः शैलं तं वासयन्तीव मधुमाधवगन्धिनः। मधुपुष्परजः पृक्तं गन्धम् आदाय पुष्कलं प्रववौ वर्धयन् कामं रावणस्य सुखोऽनिलः। गेयात् पुष्पसमृद्ध्या च शैत्याद्वायोर्गिरेर्गुणात् प्रवृत्तायां रजन्यां च चन्द्रस्योदयनेन च। रावणः सुमहावीर्यः कामस्य वशमागतः विनिश्वस्य शशिनं समवैक्षत। एतस्मिन्नन्तरे तत्र दिव्याभरणभूषिता सर्वाप्सरोवरारम्भा दिव्यपुष्पविभूषिता। दिव्यचन्दनलिप्ताङ्गी मन्दारकृतमूर्धजा दिव्योत्सवकृतारम्भा पूर्णचन्द्रनिभानना। चक्षुर्मनोहरं पीनं मेखलादामभूषितं समुद्वहन्ती जघनं रतिप्राभृतमुत्तमम्।
ऋतैर्विशेषकैरार्द्रैः षडर्तुकुसुमोद्भवैः बभावन्यतमेव श्रीकान्तिद्युतिमतिह्रियाम् नीलं सतोयमेघाभं वस्त्रं समवकुण्ठिता यस्या वक्त्रं शशिनिभं भ्रुवौ चापनिभे शुभे ऊरू करिकराकारौ करौ पल्लवकोमलौ सैन्यमध्ये न गच्छन्ति रावणेनोपवीक्षिता तां समुत्थाय गच्छन्तीं कामबाणवशं गतः करे गृहीत्वा लज्जन्तीं स्मयमानोऽभ्यभाषत क्व गच्छसि वरारोहे कां सिद्धिं भजसे स्वयं कस्याभ्युदयकालोऽयं यस्त्वां समुपभोक्ष्यते त्वदाननरसस्याद्य पद्मोत्पलसुगन्धिनः सुधामृतरसस्येव कोऽद्य तृप्तिं गमिष्यति स्वर्णकुम्भनिभौ पीनौ शुभौ भीरुनिरन्तरौ कस्योरस्थलसंस्पर्शं दास्यतस्ते कुचाविमौ सुवर्णचक्रप्रतिमं स्वर्णदामचितं पृथो अध्यारोहति कस्तेऽद्य जघनं स्वर्गरूपिणम् मद्विशिष्टः पुमान् कोऽद्य शक्रो विष्णुरथास्विनौ माम् अतीत्य हि यं च त्वं यासि भीरुनशोभनम् विश्रमत्वं पृथुश्रोणि शिलातलमिदं शुभम् त्रैलोक्ये यः प्रभुश्चैव मदन्यो नैव विद्यते तदेवं प्राञ्जलिः प्रह्वः याचते त्वां दशाननः भर्तुर्भर्ता विधाता च त्रैलोक्यस्य भजस्व माम् एवमुक्ता ब्रवीद्रम्भा वेपमाना कृताञ्जलिः प्रसीद नार्हसे वक्तुम् ईदृशं त्वं हि मे गुरुः अन्येभ्यो हि त्वया रक्ष्या प्राप्नुयां धर्षणं यदि तद्धर्मतः स्नुषातेऽहं तत्त्वमेव ब्रवीमि ते अथाब्रवीद्दशग्रीवः चरणाधो मुखीं स्थितां रोमहर्षम् अनुप्राप्तां दृष्टमात्रेण तां तदा सुतस्य यदि मे भार्या ततस्त्वं हि स्नुषा भवेः बाढमित्येव सारम्भा प्राह रावणमुत्तरम् धर्मतस्ते सुतस्याहं भार्या राक्षसपुङ्गवा पुत्रः प्रियतरः प्राणैः भ्रातुर्वैश्रवणस्य ते विख्यातस्त्रिषु लोकेषु नलकूबर इत्ययं धर्मतो यो भवेद्विप्रः क्षत्रियो वीर्यतो भवेत्
क्रोधाद्यश्च भवेदग्निः क्षान्त्या च वसुधा समः तस्यास्मि कृतसङ्केता लोकपालसुतस्य वै तमुद्दिश्य तु मे सर्वं विभूषणमिदं कृतम् तथा तस्य हि नान्यस्य भावो मां प्रतितिष्ठति तेन सत्येन मां राजन् मोक्तुम् अर्हस्य रिन्दमा स हि तिष्ठति धर्मात्मा मां प्रतीक्षं समुत्सुकः तत्र विघ्नं सुतस्येह कर्तुं नार्हसि मुञ्च माम् सद्भिराचरितं मार्गं गच्छ राक्षसपुङ्गवा माननीयो मम त्वं हि पालनीया तथास्मि ते एवमुक्तो दशग्रीवः प्रत्युवाच विनीतवत् स्नुषास्मि यदवोचस्त्वं एकपत्नीष्वयं क्रमः देवलोकस्थितिरियं सुराणां शाश्वती मता पतिरप्सरसां नास्ति न चैकस्त्रीपरिग्रहः एवमुक्त्वा सतां रक्षः निवेश्य च शिलातले कामभोगाभिसंसक्तः मैथुनायोपचक्रमे सा विमुक्ता ततो रम्भा भ्रष्टमाल्यविभूषणा गजेन्द्राक्रीडमथिता नदीवाकुलतां गता लुलिताकुलकेशान्ता करवेपितपल्लवा पवनेनावधूतेव लता कुसुमशालिनी सा वेपमाना लज्जन्ती भीता करकृताञ्जलिः नलकूबरमासाद्य पादयोर्निपपातः तदवस्थाञ्च तां दृष्ट्वा महात्मा नलकूबरः अब्रवीत् किमिदं भद्रे पादयोः पतितासि मे सा वै निःश्वसमाना तु वेपमाना कृताञ्जलिः तस्मै सर्वं यथा तत्त्वम् आख्यातुम् उपचक्रमे एष देवदशग्रीवः प्राप्तो गन्तुं त्रिविष्टपम् तेन सैन्यसहायेन निशेयं परिणामिता आयान्ती तेन दृष्टास्मि त्वत्सकाशमरिन्दमा गृहीता तेन पृष्टास्मि कस्य त्वमिति रक्षसा मया तु सर्वं यत् सत्यं तस्मै सर्वं निवेदितं काममोहाभिभूतात्मा नाश्रौषीत् तद्वचो मम याच्यमानो मया देव स्नुषातेऽहमिति प्रभो तत्सर्वं पृष्ठतः कृत्वा बलात् तेनास्मि धर्षिता एवं त्वम् अपराधं मे क्षन्तुम् अर्हसि सूरता न हि तुल्यबलं सौम्य स्त्रियाश्च पुरुषस्य च
एतच्छ्रुत्वा तु संक्रुद्धः तदा वैश्रवणात्मजः धर्षणां तां परां श्रुत्वा ध्यानं सम्प्रविवेशः। तस्य तत् कर्म विज्ञाय तदा वैश्रवणात्मजः मुहूर्तात् क्रोधतां राक्षः तोयं जग्राह पाणिना। गृहीत्वा सलिलं सर्वम् उपस्पृश्य यथाविधि उत्ससर्ज यथा शापं राक्षसेन्द्राय दारुणम्। अकामातेन यस्मात् त्वं बलात् भद्रे प्रदर्शिता तस्मात् स युवतीमन्यां नाकामामुपयास्यति। यदा ह्यकामां कामार्तः धर्षयिष्यति योषितं मूर्धा तु सप्तधा तस्य शकली भविता तदा। तस्मिन्नुदाहृते शापे ज्वलिताग्निसमप्रभे देवदुन्दुभयो नेदुः पुष्पवृष्टिश्च खाच्युता। पितामहमुखाश्चैव सर्वे देवाः प्रहर्षिताः ज्ञात्वा लोकगतिं सर्वां तस्य मृत्युञ्च रक्षसः। ऋषयः पितरश्चैव प्रीतिमापुरनुत्तमाम्। श्रुत्वा तु स दशग्रीवः तं शापं रोमहर्षणं नारीषु मैथुने भावं नाकामास्वभ्यरोचयत्। तेन नीताः स्त्रियः प्रीतिम् आपुः सर्वाः पतिव्रताः नलकूबरनिर्मुक्तं शापं श्रुत्वा मनः प्रियम्। इति आर्षे श्रीमद् रामायणे वाल्मीकीये आदिकाव्ये उत्तरकाण्डे 26 सर्गः।